अद्य 23-अधिक-द्विसहस्रतमस्य विक्रमसंवत् वर्षस्य चैत्रशुक्लनवमी दिनमेव रामनवमी दिनमेव 26-अधिक-द्विसहस्रतमस्य वर्षस्य मार्च् मासस्य आङ्ग्लेय दिनदर्शिका प्रकारेण मार्च् मासस्य 26 दिनाङ्कः। अद्य पवै अत्र मुम्बय्यां मध्ये बृहन् रामनवमी आघोषः प्रचलति। इदानीं तत्रैव अस्मि अहम्। अत्र गौरी शेट्टी फौण्डेशन् इति नाम्ना संस्थायाः कार्यक्रमः एव। तत्र बाबू शेट्टी महोदयः इति पवै मध्ये नागरिकः अस्ति। सः तु सनातनविश्वासी एव, अतः तस्य मातुः नाम एव गौरी शेट्टी, तस्य एव फौण्डेशन् अस्ति। तेन कृतः कार्यक्रमः बहु सम्यक् रीत्या सङ्गीतवाद्यघोषाः सर्वाः अत्र सन्ति एव। बहु सम्यक् रीत्या अत्र बहवः जनाः आगत्य हनुमतः दर्शनं कुर्वन्ति। हस्ते रामस्य लघु विग्रहः अपि अस्ति। बहु सम्यक् रीत्या अत्र सर्वम् इदानीं कुर्वन्तः सन्ति। बाबू शेट्टी महोदयस्य कृते विशेषधन्यवादः। प्रतिवर्षं सः एतादृशम् अत्र पवै मध्ये करोति एव। रामनवमी दिने सनातनविश्वासी एव, हिन्दुधर्मविश्वासी, अतः सः एतस्मिन् विषये तस्य विशेषरुचिः अपि अस्ति। हिन्दू ऐक्यविषये विशेषधन्यवादः तस्य कृते। अत्र आगत्य सर्वं द्रष्टुं मम अपि महासौभाग्यम् अभवत्। शेट्टी महोदयेन सह, बाबू शेट्टी महोदयेन सह मेलनमपि अभवत्। धन्यवादः।